उत्तानपादनुवृत्तेर्मनुनन्दनस्य जाया बभूवसुरुचिर्नितरामभीष्टा अन्या सुनीते भक्तुरनादृशासा त्वामेव नित्यमगतिः कर्णं गताभूत् अङ्केऽपि दुःस्थुरिजिपुत्रकमुत्तमं तं दृष्ट्वा ध्रुवः किल सुनीतिसुतोऽधिरोक्षन् आचिक्षिपे किल शिशुसुतरां सुरोच्च दुःस्थन्त्यजा खलु भवद्विमुखैरसूया त्वन्मोहिते पितरि पश्यति दारवश्ये दूरं दुरुक्ति निहतः सगतो निजाम्बां सापि स्वकर्मगति सन्तरणाय पुंसां त्वत्पादमेव शरणं शिशवे शशंस आकर्ण्यसोऽपि मवदर्चन निश्चितात्मा माने निरेत्य नगरात् किल पञ्चवर्षः सन्दुष्टनारदनिवेदितमन्त्रमार्गः त्वामारराधतपसा मधुकाननान्ते ताते विषण्णहृदये नगरीं गतेन श्रीनारदेन परिसान्त्वितचित्तवृत्तौ बालस्त्वदर्पितमना क्रमवर्धितेन निन्ये कठोरतपसा किल पञ्चमासान् तावत्तपोबलनिरुच्छसिते दिगन्ते देवातितत्त्वन्मुलयत्करुणार्धचेताः त्वद्रूपचिद्रसनिलीनमते पुरस्तात् आविर्बभूविद विभो गरुडाधिरूढः त्वद्दर्शनप्रमदभारतरङ्गितं तं दृग्भ्यां निमग्नमिव रोपरसायने ते तुष्टूषमाणमवगम्य कपोलदेशे संसृष्टवासिधरेण तथाधरेण तावद्विबोधविमलं प्रणुवन्तमेनम् अभाषतास्त्वमवगम्य तदीयभावं राज्यं चिरं समनुभूय भजस्व भूयः सर्वोत्तरं ध्रुवपदं विनिवृत्तिहीनम् इत्योजिषे त्वयि गते नृपनन्दनोऽसौ आनन्दिताखिलजनो नगरीमुपेतः रेमे चिरं भवदनुग्रहपूर्णकामः ताते गते जवलमाधुतराज्यभारः यक्षेण देवनिहते पुरदुत्तमेऽस्मिन् यक्षैषु युद्धनिरतो विरतो मनुक्त्या शान्त्या प्रसन्नहृदयाद्धनदादुपेतात् त्वद्भक्तिमेव सुदृढाम् अरुणोन्महात्मा अन्ते भवत्पुरुषनीतविमानयातो मात्रा समं ध्रुवपदे मुदितो अयमास्ते एवं स्वभृत्यजनपालनलोलधित्वं वातारयाधिपनिरुन्धि ममामयोघान्।